सुन्दरा सुजिः। ॐ पुण्डरीकाक्ष पुनातु, पुण्डरीकाक्ष पुनातु, पुनातु पुण्डरीकाक्षः। स्वस्ति तिरकरणम्। ॐ वा स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। द्यौः शान्तिरन्तरिक्षगुं शान्तिः, पृथिवी शान्तिरापः, शान्तिरौषधयः, शान्तिः वनस्पतयः, शान्तिर्विश्वे देवाः, शान्तिर्ब्रह्म, शान्तिः सर्वगुं शान्तिः, शान्तिरेव शान्तिः, सा मा शान्तिरेधि। यतो यतः समीहसे ततो नो अभयं कुरु। शं नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। मातापितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो तीर्थेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। श्रीगुरुचरणकमलेभ्यो नमः। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवां वन्दे वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकां। वक्रतुण्डमहाकाय सूर्यकोटि समप्रभ, निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान्, सरस्वतीं प्रणम्यादौ सर्वकामार्थसिद्धये, धर्मकामार्थसिद्धये, सिद्धिबुद्धिसहिताय स्वस्ति। श्रीमन्महागणाधिपतये नमः। दक्षिणहस्तेन गन्धाक्षतपुष्पाणि दुर्वाङ्कुराणि चादाय सङ्कल्पं स्मरेयुः। ॐ तिथि विष्णुस्वभावारो नक्षत्रं विष्णुरेव च, योगश्च करणश्चैव सर्वं विष्णुमयं जगत्। ॐ विष्णोर्विष्णोर्विष्णुः। श्रीमद्भगवतो महापुराणपुरुषोत्तमस्य विष्णुराज्ञाः प्रवर्तमानस्य श्रीब्राह्मणो द्वितीये प्रार्थे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्तैकदेशान्तर्गते अभिमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते हॅलो. भागीरथ्याः उत्तरवाहिन्याः पश्चिमे दिग्भागे प्रभवादिषष्टि संवत्सराणाम मध्ये अस्मिन् वर्षे रौद्रनामाब्द संवत्सरे श्रीसूर्ये सौम्यायने सौम्यगोलः ग्रीष्म ऋतौ मासानां मासोत्तमे मासे महामाङ्गल्यप्रदमासे शुभे ज्येष्ठमासे शुक्ले पक्षे शुक्लपक्षीय अद्य सप्तम्यां महापर्वणपुण्यतिथौः अद्य सूर्यवासरान्वितायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभचन्द्रे शुभसूर्ये श्रेषे शुग्रहेषु यथा यथा राशियस्थान स्थितेषु तत्सु एवं ग्रह गुणगणविशेषणविशिष्टायां वेलायां शुभपुण्यतिथौ गोत्रनामः स्वस्वगोत्रनामधेयः बोलिका मम आत्मनः श्रुति स्मृति पुराणोक्त वेदोक्त शास्त्रोक्त पुण्यफल प्राप्त्यर्थम कायिक वाचिक मानसिक संसारिक सांसार्गिक ज्ञान। ज्ञात अज्ञात सर्व दोष पाप शमनार्थम शरीरे आरोग्यता प्राप्त्यर्थम मनसे ईप्सित सकल कामना सनसिद्ध्यर्थम विशेषतः मातेश्वरी गंगा।